नमस्सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अभ्यासवर्गे समेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धाङ्गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। नमस्ते। अद्यतन अभ्यासाः सन्ति वर्णविभागस्य अभ्यासाः। प्रथमः अभ्यासः अस्ति, ये वक्तुमिच्छन्ति हस्तमुन्नयन्तु, अहम् आह्वयामि क्रमशः। अखिला सुरेश। नमस्ते नमस्ते महोदय। नमस्ते। दीर्घ ऊकारः अनन्तरं तस्य उपरि एक लघु रेखाचिह्नः भवति। उत्तमम्। दीर्घ ऊकारः स्वरितः इत्यतः उपरि रेखा, अननुनासिकः उकारः, दीर्घः उकारः। सम्यक्, धन्यवादः। अनन्तरं जयंती कृष्णा महोदय। नमस्ते, सुप्रभातं महोदय। नमस्ते। नमस्ते महोदय। प्लुतः ईकारः अधः अनुदात्तरेखा उपरि अनुनासिकचिह्नम्। आम्, न श्रूयते। उपरि अनुनासिकचिह्नम् महोदय, मध्ये किञ्चित् न श्रुतं, पुनः वदति वा? अस्तु महोदय। प्लुत ईकारः नम्बर् 3 चिह्नम् अस्ति अत्र। अधः रेखा अनुदात्तरेखा अधः, उपरि अनुनासिकचिह्नम्। उदात्तः वा अनुदात्तः? अनुदातः। अधः रेखा भवति अनुदात्तस्य। अग्रे अनुनासिकः किं भवति? अनुनासिकचिह्नम् उपरि किं भवति? चन्द्रबिन्दुः भवति। प्लुत इकारः त्रीणि इति संख्यया दर्शनीयम्। अनुदातः अधः रेखा भवति, अनुनासिकः उपरि चन्द्रबिन्दुः। अग्रे एन् गणेशन् महोदय। एन् गणेशन् महोदय। नमस्कारः। नमस्कारः। दीर्घः उदात्तः अनुनासिकः एकारः। एकारः स्थापयित्वा उदात्तः किमपि रेखा नास्ति, उपरि नास्ति, अधः अपि नास्ति। अनुनासिकः चिह्नम् उपरि अर्धचन्द्रबिन्दुः, चन्द्रबिन्दुः। ओके। एकार उपरि केवलम् अर्धचन्द्रबिन्दुः। सत्यम्। एकारः उपरि चन्द्रबिन्दुः। उदात्तः इत्यतः उपरि अधः रेखा नास्ति। उदात्तः किमपि रेखा नास्ति, उपरिपि न, अधः अपि न। अनुनासिक चिह्नम् अर्धचन्द्र बिन्दु। ओके। अतः एकार उपरि तत् चिह्नं भवति। ओके। सम्यक् सम्यक्, धन्यवादः।
राघवेंद्र पुरोहित महोदय। हरि ओम भगिनी। नमस्ते महोदय। नमस्ते। हरि ओम। नमस्ते। अत्र वर्णः अस्ति लकारः ह्रस्वः, तस्य ह्रस्वः लकारः, लकारं प्रथमं लिखित्वा अनन्तरम् अनुदात्तः अधः एक रेखा लेखनीयम्। अननुनासिकः अस्ति इत्यतः चन्द्रबिन्दुः नोपेक्षते, केवलं लकारः अधः रेखा। लकारः अधः अनुदात्तः इत्यतः अधः रेखा भवति। धन्यवादः। धन्यवादः। अग्रिम प्रश्नः। शारदा जी महोदय। नमस्ते। नमस्ते। ह्रस्वः स्वरितः अनुनासिकः औकारः, तत्र किमपि लेखितुं न शक्यते, औकारः दीर्घः एव। सत्यम्। अतः किमपि लेखितुं न शक्यते। कदाचित् भ्रमः स्यात्, प्रश्ने दोषः वा इत्यादि। प्रश्ने दोषः नास्ति। औकारः ह्रस्वः औकारः नास्ति, औकारः एव दीर्घः एव, अतः उत्तरं मम छात्रैः एवं वक्तव्यम्, औकारः ह्रस्वः औकारः नास्ति इत्येव उत्तरम्। अत्र प्रश्ने दोषः नास्ति। दीर्घ ह्रस्वः औकारः नास्ति। धन्यवादः। अग्रिमः। सरिता जोशी महोदय। अन्म्यूट् कुर्वन्तु, सेल्फ् म्यूटेड् अस्ति। धन्यवादः। नमस्कारः। दीर्घः उदात्तः अनुनासिकः अकारः, अत्र दीर्घ अकारः आ अस्ति, उदात्तः कोऽपि चिह्नः नास्ति, अनुनासिक अस्ति चन्द्रबिन्दु सहित आ चन्द्रबिन्दु। उत्तमम्। आकारः चन्द्रबिन्दुः, उदात्तः इत्यतः रेखा नास्ति, दीर्घः उदात्तः अनुनासिक अकारः। धन्यवादः। शिखर गौड़ महोदय। नमो नमः। श्रूयते वा? नमः। श्रूयते। ऋकार, तस्य अनन्तरं त्रीणि अङ्कस्य चिह्न, उपरि स्वरचिह्न। आम्। अनुनासिकः तत्र किमपि क्रियते? अन्य नास्ति। अन्य चिह्नं नास्ति। विकारः प्लुतः इत्यतः 3D इति अनेन चिह्नेन द्रष्टव्यं, दर्शनीयं। स्वरितः उपरि रेखा। धन्यवादः। श्यामला रामचन्द्रन् महोदय। ह्रस्वः उदात्तः अनुनासिक ईकारः, ई चन्द्रबिन्दु, अनुनासिक इत्यनेन चन्द्रबिन्दु, उदात्त कोऽपि चिह्नं नास्ति, ह्रस्व ई उपरि चन्द्रबिन्दु। समीचीनं। इकारः ह्रस्व इकारः, अनुनासिकः उपरि चन्द्रबिन्दु। धन्यवादः। श्रीनिवासन महोदय, अग्रिम प्रश्नः।
महोदय श्रीनिवासन महोदय वदन्तु। हरि ओम्। न श्रूयते। सुधा श्रीकांत, सुधा महोदय। सुधा महोदय श्रूयते वा महोदय? नमस्कारः। आं श्रूयते। नमस्कारः, श्रूयते। दीर्घः अनुदात्तः अनुनासिकः लकार, सो लकारे दीर्घः नास्ति। सत्यं, तदेव उत्तरं। लकारस्य दीर्घः लकारः नास्ति। अत्रापि प्रश्ने दोषः नास्ति। एवं दीर्घलकारः नास्ति इत्येव उत्तरम् अत्रापि अपेक्षितमासीत्। अवगतम्, धन्यवादः। धन्यवादः। सुजाता मुकुंदन, सुजाता भगिनी। नमस्ते। हरि ओम्। नमस्ते। नमस्ते। दीर्घः स्वरितः अनुनासिकः ऐकारः। अत्र ऐ इति लिखित्वा पुनः एकवारं पुनः प्रश्नं पठतु भगिनी। दीर्घः स्वरितः अननुनासिकः ऐकारः। तत्र ऐ इति लिखित्वा स्वरितः इति कारणात् एकम् उपरि एकां रेखां स्थापनीयम्। अनुनासिक इति कारणात् चन्द्रबिन्दुः नास्ति। अतः ऐ उपरि अनुनासिका इत्युक्ते तत्र चन्द्रबिन्दुः भवति। अनुनासिक कारणात् चन्द्रबिन्दुः नास्ति। ऐ उपरि एकां रेखा एव। आम्, सत्यं। धन्यवादः। ऐकारः स्वरितः इत्यतः उपरि रेखा भवति। श्रूयते वा इदानीं सर्वेभ्यः? आम्, श्रूयते। आम्, प्रश्नाः केचन सन्ति। ह्रस्वः तदेव ह्रस्वः औकारः विषये प्रश्नः अस्ति। तदेव ह्रस्वः औकारः। प्रीवियस् स्लैड् एकनिमेषम्। ह्रस्वः औकारः, तत्र ह्रस्वः औकारः नास्ति इत्येव उत्तरं। प्रश्नः दोषः नास्ति, ह्रस्व औकारः नास्ति इति स्पष्टं भवेत्। तदर्थमेव एषः प्रश्नः पृष्टः। होम्वर्क्, गृहकार्यम् एतत् सर्वमपि संस्कृत फ्रम् होम् व्योमा वेब्सैट् मध्ये एव अयं कोर्स् पेज् मध्ये एव सन्ति, द्रष्टुं शक्नुवन्ति। सुंदरी सिद्धार्थ, सुंदरी माता भगिनी। मम एकः प्रश्नमस्ति, वर्ण विभागमस्ति न अस्मिन् त्रयः श्लोकाः पठ्यन्ते प्रार्थनारूपेण। तृतीयप्रार्थनां विषये किञ्चित् प्रष्टव्यमस्ति। अग्रिमकक्षायां सौम्या महोदयां पृच्छामि अथवा भवद्भिः?
तृतीयपद्यम् अधिकृत्य किञ्चित् प्रष्टव्यमस्ति। किं पद्यं सम्यक् न श्रूयते? किं पद्यम्? अहं करोमि, श्रूयते किम्? अहं करोमि, आं श्रूयते। लघुसिद्धान्तकौमुदीम् इति कथयामि। तत्र नमः इत्यस्य तु न अस्ति। मम श्रूयते किम्? आमामाम्। कुत्र? मङ्गलश्लोके तृतीयपदे वा? तृतीयपदे। अन्यस्मिन् दिने पृच्छामि चेत् पृच्छामि, अद्य तु लीव् इट्। एतत्तु मुख्यं कार्यमस्ति वर्णस्य पूर्णनाम। अन्यस्मिन् दिने पृच्छामि, आवश्यकं नास्ति। इति शब्द, इति अक्षरः ह्रस्वः, अनुनासिकः, उदात्तः। चतुर्थः उदात्तः, अनुनासिकः, इकारः। धन्यवादः, धन्यवादः। अग्रिमः सूर्य विवेकानंद श्रीपाद महोदय। अन्म्यूट् कुर्वन्तु। नमस्कारः महोदय। नमस्कारः। दीर्घः अनुदात्तः अनुनासिकः अकारः। अकारः, उत्तमं। दीर्घः अनुदात्तः अनुनासिकः अकारः। धन्यवादः। सुशील महोदय। सुशील महोदय। प्लुतः उदात्तः अनुनासिकः एकारः। समीचीनं। प्लुतः उदात्तः अनुनासिकः एकारः। धन्यवादः। उमादेवी भगिनी। दीर्घः। नमस्ते भगिनी। नमस्ते नमस्ते। दीर्घः स्वरितः अनुनासिकः उकारः। दीर्घः स्वरितः अनुनासिकः उकारः। उत्तमं, धन्यवादः। उषा लक्ष्मणन् महोदय। ह्रस्वः उदात्तः अनुनासिकः ऋकारः। पुनः एकवारं। ह्रस्वः उदात्तः अनुनासिकः ऋकारः। तत्र अधः रेखा अस्ति, तदा किं भवति? अधः रेखा अनुदात्तः। अनुदात्तस्यैव अधः रेखा भवति, स्वरितस्य उपरि वर्टिकल रेखा भवति। उदात्तः चेत् सेम् पिच् इति भवति, रेखा न भवति। अत्र रेखा अधः अस्ति, अनुदात्तः भवति। अवगतम्? अवगतं भगिनि। ह्रस्वः अनुदात्तः अनुनासिकः ऋकारः। धन्यवादः। धन्यवादः। अग्रे वरुण महोदय।
वरुण महोदय श्रूयते वा? श्रूयते श्रूयते वा? आं महोदय नमो श्रूयते। नमः। नमस्ते। प्लुतः प्लुतः उदात्तः अनुनासिकः अकारः। अकारः समीचीनं। प्लुतः उदात्तः अनुनासिकः अकारः। धन्यवादः। अग्रे। वीणा शेट्टी महोदया, वीणा भगिनी। ह्रस्वः स्वरितः अनुनासिकः ऋकारः। पुनः एकवारं। हलो, नमस्ते भगिनी। पुनः श्रूयते, पुनः एकवारं वदतु भगिनी। श्रूयते? हलो, नमस्ते भगिनी। श्रूयते, पुनः एकवारम् उत्तरं वदतु। पुनः अगेन, कैन यू रिपीट इट? भगिनी पुनः वदतु एकवारं। हेलो, ओके, वदति वा भगिनी? श्रूयते? पुनः एकवारं वदतु। ओके, नमस्ते भगिनी। ह्रस्वः स्वरितः अनुनासिकः ऋकारः। अत्र अनुनासिकः कथं भवति? चन्द्रबिन्दुः अस्ति चेत् अनुनासिकः भवति। अननुनासिकः। अननुनासिकः, क्षम्यताम्। चिन्ता नास्ति। अनुनासिकः इत्युक्ते अनुनासिकया सहितं, अग्रे पठिष्यते। अनुनासिकः यत्र चन्द्रबिन्दुः नास्ति तत्र अननुनासिकः इति भवति। अननुनासिकः, अनुनासिकः। अनु इत्युक्ते अनुजः, अनुगच्छति इति इत्यादि वदामः। अनु इत्युक्ते सहितम् इत्यर्थः। अतः एव अत्र नासिकायाः उच्चारणं भवति। अतः अनुनासिकः, यत्र न भवति अननुनासिकः। अननुनासिकः। धन्यवादः। ह्रस्वः स्वरितः अननुनासिकः ऋकारः। अग्रे वेङ्कटकृष्ण महोदय, अन्म्यूट् कुर्वन्तु। नमस्ते भगिनी। सेल्फ म्यूटेड। नमस्ते भगिनी, श्रूयते खलु? अष्टमः प्रश्नः। वदन्तु। श्रूयते। अष्टमः प्रश्नः। दीर्घः अनुदात्तः अनुनासिकः ओकारः। उत्तमं। दीर्घः अनुदात्तः अनुनासिकः ओकारः। धन्यवादः। विजयलक्ष्मी भगिनी। विजयलक्ष्मी भगिनी। आम्, श्रूयते? आं भगिनी, श्रूयते। प्लुतः स्वरितः अननुनासिकः लकारः। लकारः, सम्यक्। प्लुतः स्वरितः अननुनासिकः लकारः। धन्यवादः। अन्तिमः प्रश्नः। रमा गुरुराजन महोदय। रमा गुरुराजन, नमस्ते। श्रूयते वा? आं श्रूयते भगिनि। आमां श्रूयते। दीर्घः उदात्तः अननुनासिकः ऐकारः। ऐकारः, सम्यक्। दीर्घः उदात्तः अननुनासिकः ऐकारः।
अभ्यासः समाप्तः। कोऽपि प्रश्नः? भगिनी? आम् भगिनी वदतु। नमस्ते। श्वः कक्षा भविष्यति किं? नास्ति खलु? का सूचना आगता? ह्यः भगिनी सौम्या भगिनी उक्तवती अग्रिमसप्ताहे, परन्तु अहं विस्मृतवती सोमवासरे वा शुक्रवासरे वा इति अहं विस्मृतवती। अस्तु, चिन्ता मास्तु भगिनी, अनन्तरं विषये सूचना आगमिष्यति। आम्, मेल् स्वीकुर्वन्तु, सूचना अपि प्राप्नुमः वयम्। अस्तु, धन्यवादः, चिन्ता मास्तु। केचन प्रश्नाः सन्ति, यदि यावत् शक्यम् अहम् उत्तरं ददामि, अन्यत् सर्वं भगिनीं वयं पृच्छामः। अननुनासिकः इत्युक्ते अनुनासिकः एव वक्तुं साधु वा? अनुनासिकः भिन्नः। अनुनासिकः इत्युक्ते यत्र नासिकासहित उच्चारणं भवति सः अनुनासिकः। यत्र नासिकासहित उच्चारणं न भवति सः अननुनासिकः इति भवति। पद्मनाभन् महोदय, स्पष्टं वा? पद्मनाभन् महोदय, प्रश्नः? प्रश्नः एव अननुनासिका is different from anunasika. So anunasika, yes, it is different, definitely. Yeah, so anunasika is acceptable, right? Where that nasal sound is there, it is anunasika. Where it is not there, it is ananunasika. Like how it is nyayah anadhyanam, like that we say, no? So ana, it is like the negative sense. Na anunasikah, ananunasikah. Okay, spashtam. How to write dirgha r? Dirgha r, tatra ऋकार मध्ये कथं लिखामः? जस्ट एस् इति भवति। दीर्घ र अधः एक वयं कीबोर्ड मध्ये यदि पश्यामः एवं सिम्बल् आगच्छति, रिवर्स् 3 इव भवति, स एव दीर्घ ऋकारः। कीबोर्ड मध्ये यदि पश्यामः तद् ज्ञायते। जस्ट यस् इति यत्र भवति तत्र केवलं ऋकारः, अधः एकं रिवर्स् 3 इव भवति एकं चिह्नं, स एव दीर्घ ऋकारः। एक्साम्पल् वर्ड् यूसिङ्ग् दीर्घ ऋकारः वयं पृच्छामः, अहमपि मया न ज्ञायते। पितॄणाम् इति भवति खलु, तत्र भवति? तत्र तु आम्, तत्र तु तकारस्य एव ऋ भवति, योजनेन भवति। भवति पृथक्तया ऋ इत्यस्य उदाहरणम् अहं न जानामि, वयं पृच्छामः, भगिनीं पृच्छामः। यत् प्रश्नं भगिना पृष्टं सूत्रम् अवगम् एतत् भवति श्लोकः। तद् श्लोकस्य विषये प्रश्नः आसीत्। कः प्रश्नः एकवारं? अस्तु, तस्मिन् विषये भगिनी उत्तरं वदिष्यति।
Second question, Akarah itself. Pronounced as Dirgha. Lalita Ganeshan Mohdaya. The second question, Akarah. Akarana, not pronounced as Dirgha. Lalita Ganeshan Mohdaya, Prashnah Kaha? Ekanimisha. Lalita Mohdaya. Self muted इति अस्ति, unmute कृत्वा वदतु. Unmute कृत्वा वक्तुं शक्नोति भगिनि. हेलो वदतु भगिनि. प्रश्न सेकेंड क्वेश्चन दीर्घ दीर्घ आकार अस्ति न परन्तु अकारः इति किम् उच्यते दीर्घः अनुदात्तः अननुनासिकः अकारः बट इट इज आकार न सो व्हाई तदेव आमां वदामि. इदानीम् आकारः इत्यस्ति तदा तस्य यदा वदामः दीर्घः अकारः क्लुतः अकारः इत्येव व्यवहारः अस्ति. यतोहि सर्वत्रापि इदानीम् अत्र ऋकारः इत्युक्ते प्लुतः इ इति 3 इति लिखामः प्लुतः इकारः. The usual convention is you are always represented with the vowel of short duration. So if, for example, akarasya hrasva dirgha pluta iti asti, tada hrasvasya eva vayam vyavaharam kurmah. hrasvah akarah. Evam dirghah akarah, it represents the a. The same way plutah akarah, that means it represents a 3. So we denote it by the akarah, the shortest, the vowel of short duration. Okay. But the letter which is being represented is the dirgha. So if it is we want to represent a, we say dirgha akarah. The same way we want to represent a 3, we say plutah akarah. Plutah akarah. Okay. So by pronouncing we can say akarah, but you have to say dirgha akarah. Okay. Yeah, we want to represent it in like that. So we say it with the rasvah akarah, dirghah akarah, plutah akarah. Just with the vowel of short duration. That's the. Thank you. Okay. Explain plutah. Plutah is that Bhagini already told in the class. It's with the matra 3 and more. That is plutah. So you have seen, right? Ukalo hrasva dirgha plutah. So that that matra of 3 counts and more is the vowel which has the duration of the 3 matras and more is plutah. Radha, Suresh, is it clear? लकारस्य प्लुतः अस्ति वा? लकारस्य प्लुतः अस्ति. लकारस्य प्लुतः अस्ति. सर्वेषां भगिनी has said in the class also, सर्वेषां वर्णानाम् अपि प्लुतः अस्ति. Different उदात्त स्वरित अनुदात्त विषये I'm not sure whether Bhagini has taken it in the class. If not, it will be covered
in the class. ऋकारस्य विषये प्रश्नाः सन्ति. How to write it and all that. पुस्तकेषु कदाचित् दोषाः भवेत्, परन्तु तदेव यत्र केवलम् अत्र पश्यन्तु, केवलम् एस् इति अस्ति, अत्र दृश्यते चेत् पश्यामः चेत् प्रश्ने अत्र अस्ति ऋकारः अस्ति किल, सप्तमः प्रश्नः ऋकारः अस्ति, केवलं यस् इति भवति. तत्र अधः एकं रिवर्स् 3 इति एवं स्थापयामः, तत्र दीर्घः ऋकारः भवति. स्वरित तदेव उदात्त अनुदात्त स्वरितविषये कक्षायां कृतं वा इति अहं न जानामि. इफ् नाट् भगिनी विल् एक्स्प्लेन् इट् इन् डीटेल्. आं भगिनी, सौम्या महोदया उक्तवती तत्र वायोः मूमेण्ट् अस्ति खलु, तद् अनुसृत्य उदात्त अनुदात्त स्वरित इति विभजनं क्रियते. परन्तु वैदिकप्रयोगे तु पिच् अनुसृत्य, स्वरम् अनुसृत्य भवति तत्र. परन्तु अत्र पाणिनेः प्रयोगे तु केवलं वायोः यत्र यावत् तस्य मूमेण्ट् अस्ति तत् अनुसृत्य एव भवति इति सा उक्तवती कक्षायां. टेक्निकलि तावत् टेक्निकलि न अपेक्षते इति कदाचित्, बट् प्राक्टिकलि तदेव. उदात्तः इत्युक्ते मीडियं पिच् भवति, नार्मल् पिच् भवति. अनुदात्तः इत्युक्ते लो पिच्, स्वरितः इत्युक्ते हायर् पिच् भवति. वयं व्यवहारे तथैव अस्ति. अध्याय सारांशस्य चर्चा विषये सूचना भविष्यति. मया सम्यक् न ज्ञायते, सूचना भविष्यति. वर्टिकल हॉरिजॉन्टल इति क्रमशः संस्कृते कौ शब्दौ द्रष्टव्यम्. अनुनासिकः बहुव्रीहिसमासः. आम्, दीर्घः लकारः नास्ति. लकारस्य ह्रस्वः प्लुतः भेदद्वयमेव अस्ति. दीर्घः लकारः नास्ति. How to pronounce अनुदात्त and स्वरित with example? वेदे एव तस्य प्रयोगः क्रियते, अतः मया कर्तुं न शक्यते. कदाचित् वेद अध्ययनं, वेदपारायणं यत्र प्रचलति तत्र वयं शृणुमः चेत् वयम् अवगन्तुं शक्नुमः. कदाचित् एवं हाई पिच् मध्ये भवति, कदाचित् एवं न्यून पिच् मध्ये वदन्ति. वेदपारायणे श्रोतुं शक्नुमः. Anyway, we'll ask Bhagini also.
Last Friday class, Abhyasa 2/3 question. तस्मिन् विषये कः श्यामला रामचन्द्रन् महोदय एकम् श्यामला भगिनी अन्म्यूट् करोतु कृत्वा कः प्रश्नः? गत शुक्रवासरे वर्णस्य पूर्णनाम लिखत अभ्यास टु तृतीय औ अनन्तरम् अनुस्वार अनन्तरं स्वरित इति वर्गे कृतवती। अभ्यास टु तृतीय एतत् अत्र कः प्रश्नः? औ अनन्तरं होम्वर्क् गृहकार्यमध्ये एतत् न दृष्टम् औ अनन्तरं द्वयरेखा अस्ति उपरि तत् कदाचित् टैपो स्यात् एकरेखा एका एव अच्छा औ एकरेखा अपस्वरित अनन्तरं गृहकार्यम् एका रेखा स्वरितस्य एका रेखा भवति। आम् एका एव उपरि एका रेखा भवति। गृहकार्यम् यूनिट् दट् नोट्स् मध्ये औ अनन्तरम् एक अनुस्वार दृश्यते। ओ कुत्र? तदेव होम्वर्क् गृहकार्यं यूनिट् मध्ये औ अनन्तरम् एक अनुस्वार दृश्यते तदेव औ अनन्तरम् अत्र अस्ति वा? प्रश्नस्य संख्यां वदतु। तावदेव औ अभ्यास होम्वर्क् नास्ति। गत शुक्रवासरे वर्गे औ अनन्तरं स्वरित द्वय स्वरितचिह्नम् अनन्तरम् एक अनुस्वार दृश्यते। ओ अनुस्वारः तदेव कन्फ्यूस् भवति। औ अनन्तरम् एक स्वरित तावदेव। ओके धन्यवादः। स्वरितः स्वरितः and अनुनासिक स्वरा come together न सः भिन्नः भवति। कदाचित् मिलित्वा अपि आगन्तुं शक्यते। स्वरितः is as we said that it's the vayu sanchara, based on that it comes, and anunasika is with the nasal sound, either nasal sound or not, and this udata anudata swarita is with the is in relation with the vayu sancharanam. So it is not dependent with each other. अनुदातस्य स्वरस्य उच्चारणं कथं भवति इत्युक्ते लो पिच् मध्ये भवति। वेदपारायणं यदि शृणुमः तदा ज्ञायते। अस्तु प्रायः समाप्तः। अन्ये केऽपि प्रश्नाः सन्ति वा? The two vertical line I am above Swarita. I'm not sure. We'll confirm with Bhagini.
अस्तु, प्रायः अन्यप्रश्नाः सन्ति चेत् we'll get it clarified by सोम्या भगिनी। अस्तु, समापयामः, मङ्गलश्लोकेन समापयामः। तेनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। Any other questions are there? Is it possible to write both? तदेव स्वरित उदात्त अनुदात्त स्वरित पुनः अनुनासिक अनुनासिक पृथक् एव भवति। We'll get it clarified. That also will get it clarified. अस्तु, धन्यवादाः।